महाभारतं घोषयात्रा। पाण्डवानां विषयं श्रुत्वा धृतराष्ट्रः पश्चात्तापम् अनुभवन् अस्ति। भविष्यतः क्लेशान् चिन्तयन् भीतः अस्ति इति ज्ञात्वा शकुनिः एतं विचारं कर्णं निवेदितवान्। अनन्तरं तौ उभौ अपि दुर्योधनसमीपं गत्वा धृतराष्ट्रस्य चिन्तनं निवेदितवन्तौ। एतद् ज्ञात्वा दुर्योधनः किं कर्तव्यतामूढः जातः। तदा कर्णः दुर्योधनम् उद्दिश्य, राजन्, भवतः बुद्धिमत्ताकारणतः ये पाण्डवाः वनवासम् आचरन्तः सन्ति तैः भीतैः भवितव्यम्, न तु तेषां राज्यम् अपि स्वाधीनीकृत्य महाराजेन सता सर्वसुखम् अनुभवता भवता। पाण्डवाः इदानीं द्वैतवने सन्ति इति श्रूयते। अस्मिन् सन्दर्भे तेषां पुरतः भवान् स्ववैभवं प्रदर्शयति चेत् ते इतोपि दुःखिताः भवन्ति। भवतः राज्ञीवासस्य स्त्रीः दृष्ट्वा द्रौपदी खिन्ना भवेत् इति उक्तवान्। शकुनिः अपि कर्णस्य वचनम् अनुमतवान्। एवमेव करणीयम् इत्यपि दुर्योधनं निवेदितवान्। तयोः वचनं श्रुत्वा दुर्योधनः, भवतोः योजना समीचीना अस्ति, किन्तु मम पिता अस्मान् द्वैतवनं प्रेषयितुम् अनुमन्यते इत्यत्र मम विश्वासः नास्ति। यतः सः पाण्डवानां दुःस्थितिं ज्ञात्वा पश्चात्तापम् अनुभवन् अस्ति इति इदानीम् एव भवद्भ्याम् उक्तम्। अतः पाण्डवानां कष्टं साक्षात् दृष्ट्वा आनन्दम् अनुभोक्तुम् अन्यः कश्चन योग्यः उपायः अन्वेष्टव्यः। एतद्विषये भवन्तौ दुःशासनेन सह समालोचनं कृत्वा योग्यम् उपायं चिन्तयित्वा श्वः मां सूचयताम्। अस्माकं प्रयाणं भीष्मेण अपि अङ्गीकरणीयम्। मम पिता भीष्मः च यथा अङ्गीकुर्याताम् तादृशः मार्गः अन्वेष्टव्यः इति उक्त्वा तौ प्रेषितवान्। अनन्तरदिने कर्णः आगत्य शकुनी दुःशासनयोः सम्मुखं दुर्योधनम् उक्तवान्। भवतां गोसमूहः द्वैतवने अस्ति। क्रूरमृगेभ्यः तेषां भीतिः यथा न स्यात् तथा तेषां रक्षणं भवतः कर्तव्यम्। एतत् कार्यनिमित्तं द्वैतवनं गच्छामः इत्युक्ते वृद्धराजः अवश्यम् अङ्गीकरिष्यति एव। वयं द्वैतवनं गत्वा कोलाहलं कृत्वा पाण्डवान् भाययाम इति। सर्वेऽपि करताडनपूर्वकं कर्णस्य उपायं प्रशंसितवन्तः। ते अनुक्षणं कञ्चन गोपालकम् आहूय उक्तवन्तः, भवान् अस्माभिः सह राज्ञः समीपम् आगत्य अस्माकं गोसमूहः द्वैतवने चरन् अस्ति इति, सः क्रूरमृगेभ्यः भीतिः अस्ति इति च वदतु इति। गोपालकः तैः दुर्नीतिभिः सह धृतराष्ट्रस्य समीपं गत्वा, प्रभो, अस्माकं गावः इदानीं द्वैतवने चरन्तः सन्ति। तस्मिन् प्रदेशे सारयुक्तः तृणराशिः अस्ति, किन्तु तत्र क्रूरमृगाणां बाधा अत्यधिका। अतः शीघ्रम् एव क्रूरमृगेभ्यः तेषां रक्षणं करणीयम् अस्ति। एतत् ज्ञापयितुम् एव अहम् अत्र आगतवान् इति उक्तवान्। तदा कर्णः शकुनिः च धृतराष्ट्रम् उक्तवन्तौ, दुर्योधनः तत्र गत्वा मृगयया क्रूरमृगान् मारयति चेत् गावः विना भीतिं सुखेन तिष्ठेयुः। न केवलं तावत्, गोवत्सान् चिह्नेन अङ्कयित्वा तेषां पोषणव्यवस्थाम् अपि कृत्वा आगन्तुं शक्यते इति। एतत् वचनं श्रुत्वा धृतराष्ट्रः उक्तवान्, क्रूरमृगेभ्यः गोरक्षणम् उत्तमं कार्यं चेदपि अस्मिन् काले द्वैतवनं प्रति भवतां गमनम् उचितम् इति न भाति। द्यूतक्रीडायां पराजयं प्राप्य वनवासम् अनुभवन्तः पाण्डवाः तस्मिन् एव वने सन्ति। भवन्तः तत्र गच्छन्ति चेत् कोऽपि अनर्थः सम्भवेत्।
अत्र भवन्तः भागिनः न चेदपि भवताम् अपकीर्तिः तु भवेत् एव। सर्पद्वेषसदृशः भीमस्य द्वेषः, द्रौपदी अपि तादृशी एव। अपि च भवताम् अपि विवेचनारहितः स्वभावः। भवतां मध्ये यदि कलहः जायते तर्हि निश्चयेन महान् अनर्थः सम्भविष्यति। एतेषु दिनेषु अर्जुनः स्वर्गं गत्वा दिव्यास्त्राणि प्राप्य आगतवान् इति श्रूयते। भवन्तः तस्य समानाः भवितुं न शक्नुवन्ति। अतः एतस्मिन् प्रसङ्गे गोरक्षणार्थं भवतां गमनं मास्तु, अन्यं कञ्चित् प्रेषयन्तु इति। तदा शकुनिः, वयं कोलाहलं न आचरामः, अन्यच्च पाण्डवानां निवासस्थानं वयं नैव गच्छामः। कानिचन दिनानि यावत् गोरक्षणं कुर्वन्तः वनविहारं कृत्वा प्रत्यागमिष्यामः। पाण्डवाः अपि धर्मात्मनः। युधिष्ठिरस्य वचनम् उल्लङ्घ्य ते अनर्थकारी कार्यं न आचरन्ति। युधिष्ठिरः तु साक्षात् धर्मस्वरूपः एव। अतः अनर्थकारिणी घटना न सम्भवेत् एव इति उक्तवान्। धृतराष्ट्रः शकुनेः वचने विश्वस्य, एवं तर्हि भवन्तः मृगयार्थं गत्वा आगच्छन्तु इति उक्तवान्। एतस्मात् अतीव सन्तुष्टः दुर्योधनः कर्ण, शकुनी, दुःशासनादीन् कांश्चन पुरजनान् तेषां पत्नीः च स्वीकृत्य घोषयात्रार्थं प्रस्थितः। सहस्रसङ्ख्याकाः रथाः, गजाः, अश्वाः, सैनिकाः, व्याधाः, वह्निमागधाः च तम् अनुसृतवन्तः। यात्रार्थम् आवश्यकानि सर्वविधानि युद्धवस्तूनि षडकद्वारा सैनिकैः नीतानि। केषुचित् एव दिनेषु सर्वे द्वैतवनं प्राप्य तत्र वासम् आरब्धवन्तः। तत्र गोसमूहं परीक्ष्य धेनूनां, वृषभाणां, महिषीणां च पृथक् गोष्ठव्यवस्था कृता। गावम् उपरि चिह्नानि कृतानि। गोरक्षकेभ्यः सूचनाः दत्त्वा तेभ्यः उपायनानि दत्तानि। तेषां विनोदपूर्वक नृत्यगानादिकं दृष्ट्वा सर्वे अतीव सन्तुष्टाः। शिबिरं प्राप्य आवश्यकं दधिक्षीरादिकं प्रभूतरूपेण लभ्यते स्म। व्याधाः मृगयां कृत्वा विविधानि मांसानि आनयन्ति स्म। दुर्योधनः महिलाभिः, बालैः, स्नेहितैः च सह वनविहारं कुर्वन् वनसौन्दर्यम् आस्वादितवान्। अनन्तरं द्वैतवनस्य मध्यभागे विद्यमानस्य कश्चित् तटाकस्य समीपे वासम् आरब्धवान्। दुर्योधनस्य आज्ञानुसारं तदीयाः अनुचराः तटाकस्य एकस्मिन् तीरे कुटीरनिर्माणम् आरब्धवन्तः। एतद् दृष्ट्वा तटाकरक्षकाः गन्धर्वयोधाः दुर्योधनस्य अनुचरान् उक्तवन्तः, अत्र केनापि वासः न करणीयः इति अस्माकं राज्ञः आज्ञा अस्ति। भवन्तः अन्यत्र कुत्रापि कुटीरं निर्माय सुखेन वसन्तु इति। सेवकानां द्वारा एतत् ज्ञात्वा दुर्योधनः सैनिकान् आहूय आज्ञापितवान् यत् गन्धर्वयोधाः इतः प्रेषणीया इति। सैनिकाः गन्धर्वयोधानां समीपं गत्वा, महाराजः दुर्योधनः अत्र विहारार्थम् आगतवान् अस्ति। अत्र विघ्नकरणं सर्वथा अनुचितम्। अतः प्रथमम् इतः निर्गच्छन्तु भवन्तः, नो चेत् भवतः सर्वान् मारयिष्यामः वयम् इति भायितवन्तः। तदा गन्धर्वयोधाः मन्दहासपूर्वकम् उक्तवन्तः, किं भवन्तः अस्मान् जानन्ति? वयं सामान्याः न। अस्माकं राजा गन्धर्वराजः चित्रसेनः। वयं सौहार्देन एव वदामः यत् भवन्तः एतं प्रदेशं विहाय युधिष्ठिरस्य आश्रमस्य समीपे अन्यत्र वा कुटीरं निर्मान्तु इति। एषः प्रदेशः अस्माकं राज्ञः विहारप्रदेशः इति। एतं विषयं सैनिकाः दुर्योधनं निवेदितवन्तः। एतत् श्रुत्वा दुर्योधनः रोषेण
माम् एव आज्ञापयतः तस्य गन्धर्वस्य कियत् धैर्यम् इति वदन् गन्धर्वाणाम् उपरि आक्रमणार्थं स्वसैन्यं प्रेषितवान्। अत्रान्तरे गन्धर्वाः चित्रसेनस्य अनुमतिं स्वीकृत्य दुर्योधनस्य सैनिकान् नाशितवन्तः। एतत् सर्वं दूरात् एव पश्यन् आसीत् कर्णः। सः दुर्योधनात् प्रशंसाम् इच्छन् गन्धर्वाणाम् उपरि आक्रमणं कृत्वा कांश्चन योधान् मारितवान्। तावता सहस्रसङ्ख्यायाः गन्धर्वाः कर्णम् आक्रान्तवन्तः। एतद्दृष्ट्वा दुर्योधनस्य सहोदराः कर्णस्य साहाय्यार्थं गतवन्तः। लघुकलहरूपेण आरब्धं घर्षणं घोरयुद्धरूपेण परिणतम् अभवत्। अनन्तरं चित्रसेनः स्वयं युद्धार्थम् आगतवान्। चित्रसेनेन यदा मायायुद्धम् आरब्धं तदा दुर्योधनस्य सैनिकाः ततः पलायितवन्तः। दुर्योधनस्य अनुजाः सैनिकानां पलायनं निवारयितुं प्रयत्नं कृतवन्तः। कर्णः धैर्येण युद्धं कुर्वन् आसीत्, किन्तु गन्धर्वसैनिकाः तदीयं रथं नाशितवन्तः। कर्णः विकर्णस्य रथम् आरुह्य ततः पलायितः। दुर्योधनः गन्धर्वाणाम् अधीनः जातः। चित्रसेनः दुर्योधनं बद्ध्वा स्थापितवान्। एतत् दृष्ट्वा गन्धर्वयोधाः दुर्योधनस्य सहोदरान् तेषां पत्नीं च बन्धने स्थापितवन्तः। गन्धर्वैः बद्ध्वा नीयमानां दुर्योधनं दृष्ट्वा कौरवसैनिकाः युधिष्ठिरस्य आश्रमं गत्वा तं प्रार्थितवन्तः। महात्मन्, सपत्नीकान् कौरवान् बद्ध्वा गन्धर्वाः गन्धमादनप्रदेशं प्रति नयन्तः सन्ति। कृपया तान् विमोचयतु भवान् इति। एतत् श्रुत्वा भीमः उक्तवान्, यत् करणीयं तत् गन्धर्वैः एव कृतम्। महत् सैन्यं सज्जीकृत्य युद्धं करणीयम् इदानीम्। कष्टे सतां सज्जनानां रक्षणं देवः एव करोति इति। तदा भीमं निवारयन् युधिष्ठिरः उक्तवान्, एवं वक्तुं एषः समयः उचितः न। कौरवाः इदानीम् अस्मान् शरणम् आगताः सन्ति। तेषां रक्षणम् अस्माकं धर्मः। अस्माकं दायादस्त्रीणाम् अपमाननम् अस्माकम् अपि अपमानाय एव। अहं यज्ञदीक्षायाम् अस्मि। अतः भवान् अर्जुनः, नकुलः, सहदेवः च अन्यैः परिवारजनैः सह गन्धर्वान् अनुसृत्य गत्वा कौरवस्त्रीणां विमोचनं कुर्वन्तु। अविवेकेन गन्धर्वैः सह युद्धं मा कुर्वन्तु। समाधानचित्ताः सन्तः एव कार्यं साधयन्तु। तत् न शक्यं चेत् एव युद्धं करणीयम्। दायादानाम् अस्माकं मध्ये यदि कलहः भवति तर्हि वयं 5, ते 100 जनाः। अन्यजनैः सह कलहः चेत् वयं 5,100 जनाः इति सदा स्मरणीयं भवद्भिः इति। एतत् श्रुत्वा अर्जुनः, भवतः वचनानुसारम् एव वयं व्यवहरामः इति उक्त्वा भीमनकुलसहदेवैः सह युद्धार्थं सिद्धः सन् वेगगामिनः रथान् आरुह्य गन्धर्वान् अनुसृत्य प्रयाणम् आरब्धवान्। कौरवसैनिकानां प्राणाः आगताः इव। पाण्डवाः अनुसृत्य आगच्छन्तः सन्ति इति ज्ञात्वा गन्धर्वाः स्थितवन्तः। अर्जुनः तेषां समीपं गत्वा, हे गन्धर्वाः, भवद्भिः नीयमानः दुर्योधनः अस्माकं सहोदरः। तं त्यजन्तु कृपया। एषः मम अग्रजस्य युधिष्ठिरस्य आशयः इति उक्तवान्। एवम् आचरणीयम् इति देवेन्द्रेण आज्ञापिताः वयम्। तस्य आज्ञापालनम् अस्माकं कर्तव्यम् इति उक्तवन्तः गन्धर्वाः। स्त्रीणां बन्धनं गन्धर्वराजस्य न शोभते। दुर्योधनम् अन्यान् च विमोचयन्तु कृपया। एतद्भवन्तः न अनुमन्यन्ते चेत् युद्धं कृत्वा वा वयम् अस्मदीयानां सर्वेषां विमोचनं निश्चयेन साधयिष्यामः इति उक्तवान् अर्जुनः।
गन्धर्वाः अपि युद्धार्थं सन्नद्धाः। पाण्डवानां गन्धर्वाणां च मध्ये युद्धम् आरब्धम्। दुर्योधनादयः यथा गृहीताः तथैव पाण्डवाः अपि गृहीतव्याः इति विचिन्त्य गन्धर्वाः पाण्डवानाम् उपरि आक्रमणं कृतवन्तः। किन्तु तेन किमपि प्रयोजनं न जातम्। अर्जुनः स्वबाणैः गन्धर्वसैनिकान् बहुधा घातितवान्। गन्धर्वैः प्रयुक्तान् बाणान् मध्ये मार्गम् एव सुलभतया निवारयति स्म अर्जुनः। युद्धे प्रचलति सत्येव चित्रसेनः अर्जुनम् उद्दिश्य, अर्जुन, मां न अभिज्ञातवान् वा भवान्? अहं भवतः स्नेहितः चित्रसेनः। दुष्टः एषः दुर्योधनः भवतां पुरतः स्ववैभवं प्रदर्श्य भवतां मनः खेदयितुं घोषयात्राव्याजेन सपरिवारं द्वैतवनम् आगतवान् अस्ति। एतत् ज्ञात्वा देवेन्द्रः कौरवान् सर्वान् गृहीत्वा गच्छतु इत्युक्त्वा मां प्रेषितवान् अस्ति। अतः अहम् आगतः अस्मि इति उक्तवान्। तदा अर्जुनः उक्तवान्, अयं दुर्योधनः दुष्टः एव स्यात् नाम, किन्तु सः अस्माकं दायादः। एतस्य विमोचनार्थम् अहम् अग्रजेन युधिष्ठिरेण आज्ञप्तः अस्मि। आज्ञापालनं मम धर्मः। भवतः मित्रं शिष्यः च अहम्। एवं प्रकारेण भवन्तं सविनयं प्रार्थयामि इति। एतत् अङ्गीकृत्य चित्रसेनः अर्जुनादिभिः सह आश्रमं गत्वा प्रवृत्तं सर्वं युधिष्ठिरं निवेदितवान्। सर्वं श्रुत्वा युधिष्ठिरः, गन्धर्वराज, भवद्भिः दुर्योधनः न मारितः यत् तत् अस्माकं सौभाग्यम् एव। महतः अनर्थात् अस्माकं वंशः रक्षितः अभवत्। भवतः दर्शनात् अहम् अतीव सन्तुष्टः। दुर्योधनादीन् इदानीम् एव विमोचयतु कृपया इति प्रार्थितवान्। युधिष्ठिरस्य वचनानुसारं चित्रसेनः कौरवाणां सर्वेषां विमोचनं कृत्वा युधिष्ठिरादीनाम् अनुज्ञां प्राप्य स्वपरिवारेण सह स्वर्गं प्रति गतवान्। अनन्तरं युधिष्ठिरः दुर्योधनं स्वसमीपम् आहूय, वत्स, इतः परं कदापि एतादृशम् अकार्यं मा करोतु। तेन भवान् सुखं न प्राप्नोति। प्रवृत्तं सर्वं विस्मृत्य सपरिवारम् अन्तःपुरं गच्छतु इदानीम् इति उक्तवान्।